श्रीगणेशाय नमः। अथ श्री आदित्यहृदय स्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वहनिः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगयजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविरविश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि
अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः। निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्रीसूर्यस्तुतिः। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते। सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः। जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अंचतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभासते। स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः। सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूयतेनेन विश्वं यत् सविता तेन कथ्यते। सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु। यस्मात् उपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभा शान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म स्तुतिभिर्गीयते मुहुः। एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमेति स्वरन्नेति स सूर्य इति कथ्यते। स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा। विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। यथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः। यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योम्निनीलत्वं यथा नीरं मरुस्थले। यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयी तनुः इत्यादीनां धर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामिततेजसे। नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यं आदित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय। नमो वै जातवेदसे
सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे। मार्तण्डाय नमस्तुभ्यं नमो द्युमणये निशम्। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे। नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः। वामतः सव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः। आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गं। भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। अथ श्री कालभैरवाष्टकम्। देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं। नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं। कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं। भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं। विनिक्वणन् मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं। स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं। मृत्युदर्पनाशनं करालदंष्ट्रमोक्षदं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम्। अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं। नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं। शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। श्रीसूर्य कालभैरव देवार्पणमस्तु। अथ श्री आदित्यहृदय स्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतो ऋणम् उपगम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो
शृणु गुह्यं सनातनम् येन सर्वा नरीन्वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वहनिः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगयजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्
रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री सूर्य स्तुतिः। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मात् उपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभा शान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्म स्तुतिभिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जुसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् यथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम् यथैव व्योम्निनीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयी तनुः इत्यादिनामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामिततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो द्युमणये निशं चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च
पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामतः सव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। अथ श्री कालभैरवाष्टकम्। देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनम् मृत्युदर्पनाशनं करालदंष्ट्रमोक्षदं काशिकापुराधिनाथकालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथकालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। श्री सूर्य काल भैरव देवार्पणमस्तु। अथ श्री आदित्य हृदय स्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो ऋणम् उपगम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं
पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वहनिः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगयजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री सूर्यस्तुतिः। प्रातः काले च यो ब्रह्मा
मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् श्रूयतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मात् उपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभा शान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जुसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् यथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम् यथैव व्योम्निनीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयी तनुः इत्यादिनामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामिततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यम् आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो द्युमणये निशं चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामतः सव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गं
भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। अथ श्रीकालभैरवाष्टकम्। देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनम् कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणनमनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनम् मृत्युदर्पनाशनं करालदंष्ट्रमोक्षदं काशिकापुराधिनाथकालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथकालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। श्रीसूर्यकालभैरव देवार्पणमस्तु। अथ श्री आदित्यहृदय स्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या
ह्यश्विनौ मरुतो मनुः वायुर्वहनिः प्रजाप्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितिः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगयजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविरविश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री सूर्यस्तुतिः। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन
ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। श्रूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मात् उपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभा शान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म स्तुतिभिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। यथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योम्निनीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयी तनुः इत्यादीनां धर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामिततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यं आदित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो द्युमणये निशं चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामतः सव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। अथ श्री कालभैरवाष्टकम्। देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं
नीलकण्ठमीप्सितार्थदायकं त्रिलोचनम् कालकालमम्बुजाक्षमक्षशूलमक्षरम् काशिकापुराधिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणम् श्यामकायमादिदेवमक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनम् मृत्युदर्पनाशनं करालदंष्ट्रमोक्षदं काशिकापुराधिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् श्रीसूर्य कालभैरव देवार्पणमस्तु। अथ श्री आदित्यहृदय स्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो ऋणम् उपगम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वहनिः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः
अग्निगर्भोदितिः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगयजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविरविश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री सूर्यस्तुतिः। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद् वृष्टिर्
वृष्टेरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् श्रूयतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस् तं सूर्यं प्रणतोऽस्म्यहम् सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मात् उपनिषद् ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभा शान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं योदिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जुसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् यथैकस्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभासं सूर्यं प्रणतोऽस्म्यहम् यथैव व्योम्निनीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयी तनुः इत्यादिनामधर्तायस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामिततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यम् आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे मार्तण्डाय नमस्तुभ्यं नमो द्युमणये निशम् चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतो धस्तथोर्ध्वतः वामतः सव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च अथ श्री कालभैरवाष्टकम् देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनम् कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे
भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनम् मृत्युदर्पनाशनं करालदंष्ट्रमोक्षदं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। श्रीसूर्यकालभैरव देवार्पणमस्तु।